प्रघण्टानिनादाभिरामं चलत्ताण्डवोत्तण्डवत्पद्मतालं लसत्तुन्दिराङ्गोपरिव्यालहारं गणाधीशमीशानसूनुं तमीडे ध्वनिध्वंसवीणालयोल्लासि वक्तुं स्फुरच्छुण्डदण्डोल्लनद्बीजपूरं गलद्दर्पसौगन्ध्यलोलाविमालं गणाधीशमीशानसूनुं तमीडे प्रकाशच्चपारक्तरत्नप्रसूनप्रवालप्रभातारुणज्योतिरेकम् प्रलम्बोदरं वक्रतुण्डैकदन्तं गणाधीशमीशानसूनुं तमीडे विचित्रस्फुरद्रत्नमाला किरीटं किरीटोल्लसच्चन्द्ररेखा विभूषम् विभूषैकभूषं भवत्वं सहेतुं गणाधीशमीशानसूनुं तमीडे उदञ्चद्भुजावल्लरी दृश्यमूलोच्चलद्भ्रूलता विभ्रमप्राजदक्षम् मरुत्सुन्दरी चामरैः सेव्यमानं गणाधीशमीशानसूनुं तमीडे स्फुरन्निष्ठुरालोलपिङ्गाक्षितारं कृपाकोमलोदारलीलावतारम् कलाबिन्दुकं गेयते योगिवर्यैः गणाधीशमीशानसूनुं तमीडे यमेकाक्षरं निर्मलं निर्विकल्पं गुणातीतमानन्दमाकारशून्यम् परं पारमोङ्कारमं नायगर्भं वदन्ति प्रगल्भं पुराणं तमीडे चिदानन्दसान्द्राय शान्ताय तुभ्यं नमो विश्वकर्त्रै च हर्त्रै च तुभ्यम् नमो नन्तलीलाय कैवल्यभासि नमो विश्वबीजप्रसीदेशसूनो इमं संस्तवं पात्ररुद्धाय भक्त्या वठेद्यस्तुमार्त्योल्लभेत् सर्वकामान् गणेशप्रसादेन सिद्ध्याति वाचो गणेशे विभो दुर्लभं किं प्रसन्ने इति श्रीमच्छङ्कराचार्यविरचितं श्रीगणेशभुजङ्गस्तुतिः।